संस्कृतमातरम्। मम नाम दिनेश कामतः। संस्कृतभारती संघटनस्य अखिल भारत संघटनमंत्री अस्मि। मम केन्द्रं देहली। देशे विदेशेषु संस्कृतभारती कार्यदृष्ट्या नित्यप्रवासी अस्मि। अहं संस्कृतक्षेत्रे नूतनः अस्मि। मम विद्यालये महाविद्यालये कदापि संस्कृतं न पठितवान्। 14 वर्षपूर्वं मम इच्छा आगता। संस्कृतभारती जनानां सम्पर्कं कृतवान्। एका भगिनी सा उक्तवती, 10 दिनानि घण्टाद्वयं प्रतिदिनं भवान् ददातु, संस्कृतेन सम्भाषणं कर्तुं शक्नोति इति उक्तवती। अहम् उक्तवान्, संस्कृतं पठन्ति 8-10 वर्षाणि पठन्ति, संस्कृतेन कदापि सम्भाषणं कुर्वन्ति इति अहं न दृष्टवान्। भवती वदति मादृशः संस्कृतम् अपठित्वा अपि 10 दिवसेषु सम्भाषणं कर्तुं शक्नोति इति भवती वदति, शक्यं वा इति अहं पृष्टवान्। निश्चयेन प्रथमदिने एव भवान् 25 वाक्यानि वदति इति उक्तवती। अस्तु इति अहं गतवान्, सम्भाषणशिबिरं प्रविष्टवान्। सा माम् उद्दिश्य मम नाम प्रतिमा, भवतः नाम किम् इति पृष्टवती। अहं चकितः। अरे, सा यत्किमपि वदति अहम् अवगच्छन्नस्मि। अहं मम नाम इति सा उक्तवती। अहमपि मम नाम दिनेशः। एवम् अहं सम्भाषणम् आरब्धवान्। एवं सा एकैकं वाक्यम् उक्त्वा भवतः नाम किं, तत्र वयं प्रायः 30-32 जनाः आस्म। भवत्याः नाम किम्, एतस्य नाम किं, तस्य नाम किम्, एतस्याः नाम किं, तस्याः नाम किम्। एवं सम्भाषणं सा पाठितवती एव। सा उक्तवती, अद्य गुरुवासरः, श्वः कः वासरः। कोऽपि उक्तवान् श्वः, सः अपि संस्कृतं न जानाति। श्वः शुक्रवासरः, परश्वः कः वासरः मां पृष्टवती। अद्य गुरुवासरः, श्वः शुक्रवासरः, परश्वः शनिवारः इति कन्नडभाषायां शनिवार इति वदन्ति, शनिवार। सा शनिवासरः इति उक्तवती। एवं पाठितवती। अनन्तरम् अहम् अनुक्षणम् अहम् आङ्ग्लमाध्यमेन पठितवान् खलु, तदर्थम् अद्य टुडे, श्वः टुमारो, परश्वः इति वक्तुं डे आफ्टर् टुमारो। संस्कृतस्य शब्दः कीदृशः, एकलघुशब्दः। अद्य, श्वः, परश्वः, केवलम् एक अक्षरं योजितवती, तस्य अर्थः एव भिन्नः। तावदेव न, आङ्ग्लभाषायाम् अद्य टुडे, श्वः टुमारो, परश्वः डे आफ्टर् टुमारो इत्युक्ते तत्र शब्दत्रयं योजनीयम्। इतोपि पश्यन्तु अग्रिमं, सा प्रपरश्वः कः वासरः। अहम् आङ्ग्लभाषया चिन्तयन् आसम्। टुडे, टुमारो, डे आफ्टर् टुमारो, डे आफ्टर् टुमारो इत्युक्ते गणना करणीया भवति। अद्य, श्वः, परश्वः, प्रपरश्वः, टुडे इट् इस् थर्स्डे, टुमारो, एवं। किन्तु संस्कृते प्रपरश्वः। एवं
संस्कृतभाषायाः विशेषता प्रथमदिने एव कथमस्ति वैज्ञानिकी भाषा एषा इति मम आसक्तिः दिने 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 वर्धिता। संस्कृतं केवलं सम्भाषणं न, पठनीयमेव। पठनीयम् इत्युक्ते कुत्रापि गच्छामि ते रामः रामो रामाः, हे राम हे रामो हे रामाः। संस्कृतं पठितुं न शक्यते व्याकरणम् इति भावः। किन्तु व्याकरणं विना भाषा नास्ति। प्रप्रथमं भाषा, पृष्ठे पृष्ठे व्याकरणं। पुरतः व्याकरणं, पृष्ठे भाषा कदापि न आगच्छति। एकवारं कुलपति महोदयाः एव बेङ्गळूरे मिलितवन्तः, प्रायः 10-11 वर्षपूर्वं मिलितवन्तः। ते उक्तवन्तः, अस्माकं राजाराम शुक्ला महोदयाः एव, ते उक्तवन्तः, ये सरल संस्कृत में बोलना कठिन है, कठिन संस्कृत में बोलना सरल है। शास्त्रज्ञानां कृते कठिन संस्कृतेन संभाषणं सरलं, किन्तु सरल संस्कृतेन संभाषणं क्लिष्टकरम् इति। अहं तु कठिन संभाषणं तु न जानामि, किन्तु सरल संस्कृतं वदन्नस्मि। मम कृते तु संस्कृतम् अत्यन्तं सरलम् इति। किमर्थम् इत्युक्ते संस्कृतम् एक गणितम् इव। कथम् इत्युक्ते अहं संस्कृतवर्णमालां पश्यन्नस्मि। संस्कृतवर्णमाला स्वरमाला अस्ति, प्रारम्भे स्वरः। अहं प्रारम्भे एव वदामि, सम्पूर्णानन्द संस्कृत विश्वविद्यालये छात्राः, प्राध्यापकाः सर्वे अपि विद्वज्जनाः। अहं तथा संस्कृतं न पठितवान् अस्मि, किन्तु संस्कृतभारत्यां सामान्यः भूत्वा, आम् आद्मी, एक लेमन् भूत्वा अहं प्रविष्टवान् अस्मि। गत 14 वर्षेभ्यः अखिलभारतदायित्वमेव दत्तवन्तः। अहं पूर्णकालिककार्यकर्ता इति कारणेन सर्वत्र अहम् अटन् अस्मि। संस्कृतभारतीजनाः संस्कृतेन सदा सर्वदा संस्कृतेन सम्भाषणं कुर्वन्ति इति कारणेन श्रुत्वा श्रुत्वा मम भाषणं सर्वत्र दृष्ट्वा श्रुत्वा अहं यद्यद् दृष्टवान् अस्मि, अहं विज्ञानस्नातकः अस्मि। गणितस्नातकः न, विज्ञाने अहं जीवशास्त्रस्य छात्रः अस्मि इति कारणेन अहं सर्वं पश्यन् अस्मि। संस्कृतभाषा एक जीवशास्त्रसम्बद्धभाषा इति, जीवन्तभाषा इति कारणेन अहं संस्कृतभाषायां वैशिष्ट्यं यद् यद् दृष्टवान् अस्मि, वैज्ञानिकवैशिष्ट्यानि, एक सामान्यजनस्य दृष्ट्या, न तु अहं तत्र वैज्ञानिकः, न तु अहं शास्त्रज्ञः, तदर्थम् एक सामान्यस्य मतम् इति एव भवन्तः पश्यन्तु। अहं संस्कृतस्य स्वरमालां पश्यामि। अ आ इ ई इति यदस्ति, तेषां क्रमः कथमस्ति इत्युक्ते, मनुष्यस्य मुखात् स्वराः ये आगन्तुं शक्नुवन्ति, सर्वे स्वराः एकक्रमेण योजिताः। यथा आ इ उ ऋ ए ऐ ओ अं अः। एतद् विहाय एतान् विहाय अन्यस्वराः मनुष्यस्य मुखात् आगन्तुं न शक्नुवन्ति एव। तत्र एतस्य एव कदाचित् पर्म्युटेशन् काम्बिनेशन् भवितुम् अर्हति, किन्तु स्वराः एते एव। विश्वस्य यत्र कुत्रापि, अहं भारतस्य भाषाः तु सम्यक् जानामि, देशे सर्वत्र अटामि इति कारणेन तत्र लदाखी भाषाम् अहं श्रुतवान् अस्मि, काश्मीरी, पूञ्छी, डोग्री इत्यादि भाषाः अहं श्रुतवान् अस्मि। ततः आरभ्य
अत्र तमिळ्, तुळु, तेलुगु, मलयाळं, कन्नडं, गुजराती, मराठी, बंगाली, असमिया, ओडिया, हिंदी, इंग्लिश, आङ्ग्लभाषामपि सर्वत्र सर्वभाषासु ये स्वराः आगच्छन्ति सर्वस्वराः अत्र सन्ति। अग्रिमम् इदानीं व्यञ्जनं वयं पश्यामः। वर्गीयव्यञ्जनं तत्र कण्ठतः आगच्छन्ति इति व्यञ्जनानि तु क, ख, ग, घ, ङ। एतान् विहाय अन्यव्यञ्जनानि न आगच्छन्ति। कण्ठतः, केवलं कण्ठतः, अन्य उपयोगः कस्यापि नास्ति तत्र। इदानीं जिह्वा तालोः स्पर्शं करोति, तत्र च, छ, ज, झ, ञ। कथं पश्यन्तु, मनुष्यस्य शरीररचना यथा अस्ति, मुखे स्नायुमण्डलं कथम् अस्ति, मुखे जबडा, तदर्थं किं वदन्ति न जानामि। एवं तत्सर्वं श्वसनं, कण्ठः, स्नायुः, तत् जा, जबडा, जिह्वा, एतत् सर्वं योजयित्वा वयं यद्यद् उच्चारणं क्रमबद्धरूपेण कर्तुं शक्नुमः तस्मिन् क्रमे एव च, छ, ज, झ, ञ। इतोपि उपरि मूर्धा याः स्पर्शं करोति जिह्वा, ट, ठ, ड, ढ, ण। दन्ताः न सन्ति शिशवः, दन्ताः पतिताः वृद्धाः, ते त, थ, द, ध, न उच्चारणं स्पष्टं कर्तुं न शक्नुवन्ति। दन्ताः अनिवार्याः, दन्त्यम्। इतोपि ओष्ठयोः प्रयोगः, ओष्ठयोः प्रयोगम् अकृत्वा उच्चारणं कर्तुं कोऽपि शक्नोति वा? प, फ, ब, भ, म। अहं तु जीवशास्त्रस्य छात्रः इति कारणेन अहं पश्यामि, समीपे सर्वत्र किं वायुमध्ये चरन्ति इति पक्षिणां भाषा कवर्गस्य च वर्गस्य। काव् काव्, कुहु कुहु इति, च्यू च्यू इत्युक्ते चिलि पिलि, एतत् सर्वं कलरवः तु क च वर्गे एव श्रूयते। अग्रिमं ट, त, ट, त, एतत्तु जलचराणां भाषा, मत्स्यानां तत्र टॉप टॉप इति करोति। तत्र मण्डूकानां भाषा वटर् वटर् इति टकारः। एवं ट, थ, मनुष्यस्य भाषा, मनुष्यः यदा मुखम् उद्घाटयति, अहं गृहस्थः नास्मि, अहं ब्रह्मचारी अस्मि, किन्तु अहं सङ्घप्रचारकः अस्मि इति कारणेन गृहेषु एव मम वासः। यत्र कुत्रापि गच्छामि, कस्यचित् कार्यकर्तुः अथवा अभिमानिनां गृहे एव निवसामि, तत्रैव भोजनं करोमि इति कारणेन गृहेषु पश्यामि, शिशोः जन्म यदा भवति तत् क्षणात् एव शिशोः मुखे भाषा का इत्युक्ते मा इति एव भवति। विभिन्नभाषासु अपि मा एव, कुत्रापि अम्मा इति भवति, कुत्रापि मा इति भवति, कुत्रापि मम्मी इति भवति। विभिन्नभाषासु विश्वे सर्वत्र मकारः एव। पितुः नाम अनन्तरं मकारेण सह आगच्छति इत्युक्ते प इति। कोङ्कणी मम मातृभाषा, तत्र प, अप्पा इति वदन्ति, बप्पा इति वदन्ति। एवं पप्पा,
एवं अरब्बी मध्ये अरब्बी तत्र फार्सी मध्ये पश्यामि तत्र अब्बा इति वदन्ति। सम्पूर्ण विश्वे पकारतः एव मनुष्यस्य भाषा प्रारम्भः। प फ ब भ म अग्रिमवर्णाः ये सन्ति य र ल व श ष स विकसितमनुष्याणां भाषा। अस्माकं वेदेषु यर लव श ष स ह ल अग्निमीळे इत्युक्ते वयं पश्यामः एवम् अस्ति यथा यथा विकासः जीवविकासः भवति तथा एव अस्माकं वर्णमाला व्यञ्जनमालायाः विकासः भवति। वैज्ञानिकी वर्णमाला अहं पश्यन् अस्मि, एतदपि पश्यामि। संस्कृतवर्णमालां यः कोऽपि जानाति इति चिन्तयतु। संस्कृतश्लोकानां स्तोत्राणाम् उच्चारणं यः कोऽपि करोति इति, सः अन्यभाषाणामपि उच्चारणं शुद्धं स्पष्टं कर्तुं शक्नोति। इदानीम् अहं संस्कृतभारत्यां संस्कृतं पत्राचारमाध्यमेन संस्कृतं पठितवान्। प्रतिदिनं पृष्ठद्वयं पठित्वा मम अपि किञ्चित् भाषा, सामान्यभाषा, सम्भाषणं संस्कृतेन एव करोमि इति कारणेन अहं यत्र कुत्रापि गच्छामि तत्र जनाः संस्कृतवर्णमालां जानन्ति इति कारणेन, गुजराती वा भवतु मराठी वा भवतु यत्र कुत्रापि, ते अन्यभाषा उच्चारणमपि स्पष्टं शुद्धं कर्तुं शक्नुवन्ति। एतदहं सर्वत्र पश्यन् अस्मि। इदानीं संस्कृतं यः जानाति सः अन्यभाषा उच्चारणं सम्यक् कर्तुं शक्नोति। उदाहरणार्थम् अहं तमिळुनाडुं गतवान्। तमिळुनाडु मध्ये जनाः तमिळु इति कन्नडभाषया तमिळु, ते तमिळु इति ळकारः नास्ति, तमिळ इति वदन्ति। तमिळ भिन्न अक्षरमेव अस्ति। कन्निमोळि तस्य स्पेल्लिङ्ग् कथं लिखन्ति? MOZHI, मोझी इति वदति चेत् तेषां कोपः आगच्छति। अहं मोझी नास्मि, मोळि अपि नास्मि, कन्निमोळि, द्राविड मुन्नेत्र कळगम्, विशिष्ट उच्चारणम्। अहं तदपि कर्तुं शक्नोमि। किमर्थम्? अहं संस्कृतं जानामि। अहं केरलं गच्छामि, तत्र केरले आलपुळा फलम् इति वयं वदामः। ते फलं न, लकारः नास्ति, फळं ळ इति एकः शब्दः संस्कृते नास्ति, किन्तु संस्कृत अक्षराणाम् उच्चारणं जानामि इति कारणेन पळम् इति वक्तुं शक्नोमि, आलपुळा इति वक्तुं शक्नोमि। एवं देशे यत्र कुत्रापि गच्छामि तेषां भाषां शृणोमि, भाषायां शब्दान् श्रुत्वा अहम् अवगन्तुमपि शक्नोमि। संस्कृतशब्दाः एव सन्ति, बहुषु भाषासु संस्कृतशब्दाः एव सन्ति इति एकः विषयः। उच्चारणं, संस्कृत उच्चारणं जानामि इति कारणेन अन्यभाषा उच्चारणमपि जानामि। तदेव इदानीम् एकः बङ्गाली अस्ति, तस्य बङ्गाली उच्चारणं शुद्धमस्ति, सम्यक् एव अस्ति, बहु एक विशिष्टा भाषा। किन्तु बङ्गाली जनः मलयालभाषां सम्यक् उच्चारणं कर्तुं न शक्नोति। मलयाळी जनः बङ्गभाषा उच्चारणमपि शुद्धं कर्तुं न शक्नोति। किन्तु संस्कृतं भवान् जानाति, संस्कृतस्य उच्चारणं जानाति चेत् मलयाळक्षेत्रं, केरळक्षेत्रं गत्वा भवान् एन्दा उण्णुमिल्ल पिण्य उण्णुमरिल्ल यथा मलयाळं जनाः वदन्ति किञ्चित् श्रोतव्यं भवति, श्रुत्वा वयं तथा एव उच्चारणं कर्तुं शक्नुमः।
एवं बंगालं गच्छामः, बंगाली जनाः यथा उच्चारणं कुर्वन्ति, विवेकानन्दो, अरबिन्दो, शुद्धमेव। अहं बंगाली भाषा सम्यक् नास्ति इति न वदामि, तत्र अरबिन्दो इति एव उच्चारणं सम्यक् एव। इत्युक्ते भवान् संस्कृतं जानाति चेत् मलयाळं भवतु, तुळु भवतु, तमिळ् भवतु, कन्नडं भवतु, बंगाली भवतु, असमिया भवतु, ओडिया भवतु, मणिपुरी, नागा, मिजो भाषा भवतु, अथवा भवान् तत्र खुमामी भाषा भवतु, पहाड़ी भाषा, अथवा पूंछी भाषा भवतु, कश्मीरी, एतत् सर्वं सर्वभाषाणाम् अपि उच्चारणं कर्तुं शक्नोति। विपरीतं विदेशी जनाः अत्र आगतवन्तः, ते अत्र नामानि सन्ति। देहली इति कीदृशं सुन्दरं नाम, संस्कृते एव अस्ति। देहली इति उच्चारणं कर्तुं न शक्तवन्तः, तेषां वर्णमालायां दकारः एव नास्ति, तत्र डी इति अस्ति, तदर्थं देहली अपि नास्ति, डेल्ही इति कृतवन्तः। अरे देहली डेल्ही इति कृतवन्तः। एवं कानपुरं ते कैनपुर इति कृतवन्तः। ते बेंगळूरुं गतवन्तः, बेंगळूरु, बेंगलोर, मैसूर, अर्थः कः इत्युक्ते संपूर्ण भाषा एव, शब्दाः एव परिवर्तिताः। तिरुवनन्तपुरम् इति कीदृशं सुन्दरं नाम त्रिवेण्ड्रम् इति कृतवन्तः। पोर्चुगीस् जनाः आगताः, गोवायां राज्यं कृतवन्तः। पोर्चुगीस् जनाः पोर्चुगीस् भाषा उच्चारणं सम्यक् कर्तुं शक्नुवन्ति, तेषां भाषा एव अस्ति, किन्तु अत्र आगत्य अत्र कोङ्कणी नामानि, कोङ्कणी भाषा शब्दाः, अनन्तरं नामानि अपि के फैं इति एव भाषा अस्ति। तत्र एक कोङ्कणी उच्चारणशैली अस्ति। के फैं, भवतः ग्रामस्य नाम किं? के फैं, तस्य स्पेल्लिङ्ग् ते पोर्चुगीस् भाषायां स्पेल्लिङ्ग् लिखितवन्तः, आङ्ग्लभाषायां वदन्ति QUEPEM इत्युक्ते क्वे पेम्। अरे के फैं, तस्य स्पेल्लिङ्ग् भिन्नं, तस्य उच्चारणं भिन्नं। पणजी, पञ्जिम् इति कृतवन्तः। अरे नामानि कुत्रापि न परिवर्तन्ते, दे आर् प्रापर् नौन्स्। प्रापर् नौन् कुत्रापि, बराक् ओबामा, इंग्लिश भाषायामपि बराक् ओबामा, सः स्पेनिश भाषायामपि बराक् ओबामा, जर्मन् भवतु, फ्रेंच भवतु, हिंदी भवतु, कन्नडं भवतु, सर्वत्र बराक् ओबामा। किन्तु तादृश नामानि अपि परिवर्तितानि, भारतीयानां नामानि परिवर्तितानि। नारायण इति अस्ति, नारायण नास्मि अहं, नारायण दिनेश लेखितुमेव न शक्नोति। कुत्रचित् तमिळ्नाडु राज्यम् अहं गच्छामि, तत्र आङ्ग्लभाषायां DHINESH, DHI, धी। अरे अहं धी नास्मि, अहं DI, दिनेश इति वदन्ति। इदानीं मोदी कृते कुत्रचित् आन्ध्रप्रदेशं गच्छतु, मोडी इति वदन्ति। अरे मोडी नास्ति, मोदी, किन्तु आङ्ग्ललिपिं पश्यन्ति, मोडी। कन्नडभाषायाम् एवं किञ्चित् भिन्नं भवति चेत् अर्थः एव भिन्नः भवति। अक्की, हक्की, अक्की तण्डुलानि, हक्की पक्षिणः, सम्पूर्णं परिवर्तितमेव भवति। किन्तु संस्कृतस्य विशेषता अस्ति वैज्ञानिकी वर्णमाला। संस्कृतवर्णमालां जानाति चेत् न तु केवलं भारतीयभाषाणां, भवान् आङ्ग्ल उच्चारणं शुद्धं स्पष्टं कर्तुं शक्नोति, जर्मन् उच्चारणं,
पोर्चुगीस् उच्चारणं, स्पेनिश, रशियन, जपानी भाषा, जापनीस्, हीब्रू भाषा, इस्रेल देशस्य भाषा, मैंडरिन, चैना देशस्य, विश्वस्य या कापि वा भाषा भवतु, भवान् स्पष्टं शुद्धम् उच्चारणं कर्तुं शक्नोति। तावदेव न, संस्कृतस्य शब्दभण्डारः अपि तादृशः अस्ति। एकवारम् अस्माकं देशस्य राष्ट्रपतिः तदा अब्दुल कलाम आसीत्। सः ग्रीस् देशं गतवान् आसीत्। तत्र राष्ट्रस्य विशिष्ट अतिथिरूपेण गतवान् आसीत्। विमानावतरणसमये राष्ट्रपतिः पेपेलियस् इति सः स्वागतार्थम् आगतवान् आसीत्। स्वागतं कुर्वन् अध्यक्ष महोदय, भवते यवनदेशे स्वागतम् इति उक्तवान्। अब्दुल कलामः चकितः, अरे संस्कृतेन वदन्नस्ति। प्रायः सांकेतिकरूपेण एकवाक्यं सामान्यतया नायकाः वदन्ति, तथा उक्तवान् स्यात् इति। अपराह्णे भोजनसमये डिन्नर् मीटिंग, लंच ऑन मीटिंग, तत्र तस्य 12 निमेषानां भाषणम् आसीत्। 10 निमेषाः अदृष्ट्वा संस्कृतेन भाषणं दत्तवान् सः पेपेलियस्। अब्दुल कलामः यद्यपि संस्कृतं पठितवान्, संस्कृतं जानाति, किन्तु संस्कृतेन भाषणं कर्तुं न शक्नोति स्म। आङ्ग्लभाषया भाषणं कृतवान्। अनन्तरं सः अनौपचारिकरूपेण तं पृष्टवान्, भवान् संस्कृतं कुत्र पठितवान् इति। सः उक्तवान्, अहं मम मातृभाषा ग्रीक् भाषा, प्राचीन ग्रीक् इदानीं मृतभाषा, प्राचीन ग्रीक् भाषा पठनीया इति मम इच्छा आगता। अहं यदा महाविद्यालय छात्रः आसम्, मम शिक्षायाः अनन्तरं तत्तु पठनीयम् इति 6 मासानाम् एक कोर्स् अस्ति, जर्मनी मध्ये पाठयन्ति, तत्र गच्छतु इति मम प्राध्यापिका उक्तवती। अहं तत्र गतवान्। तत्र मम शिक्षिका सा उक्तवती, प्रप्रथमं भवान् संस्कृतं पठतु। किमर्थम् इत्युक्ते, all the European languages you can to recollect इति कारणेन अहं संस्कृतस्य अध्ययनम् आरब्धवान्। अहं संस्कृतं जानामि इति कारणेन अहं प्राचीन ग्रीक् भाषां सम्यक् पठितुं शक्तवान्। संस्कृतं तादृशी एक वैज्ञानिकी भाषा इति सः उक्तवान्। एकभाषां पठतु, तस्याः वर्णमालां पठतु, तस्याः संख्यागणनां भवान् पठतु। भवान् विश्वस्य बह्वीनां भाषाणां वर्णमाला, बह्वीनां भाषाणां संख्यागणना 1 2 3 4 5 6 7 8 एतदेव किञ्चित् परिवर्तितं स्यात्। 2 2 भवति, 3 इति एव अस्ति। एवम् अन्य ग्रीक् भाषायाम् अपि वयं पश्यामः, तत्रापि वयं पेण्टा इति वदन्ति 5, हेक्सा 6, सप्त कृतेपि सेप्टा इति वदन्ति, आक्टो 8, 9, 10 डेसी इति वदन्ति। इत्युक्ते संस्कृते संस्कृतशब्दाः ये सन्ति ते एव तत्र परिवर्तिताः। संस्कृतशब्दानपि अहं पश्यन् अस्मि सर्वत्र। प्रत्येकं शब्दस्य अहं एकवारं पृष्टवान्, महोदय रामशब्दः इति अस्ति, राम कोऽपि वदन् आसीत् कार्यकर्ता। तत्र प्रत्येकं शब्दः तत्र संस्कृते एवम् अस्ति, शब्दनिर्माण सामर्थ्यमस्ति, एक शब्दनिर्माण एक शैली अस्ति, विशिष्टा शैली अस्ति। एवं संज्ञापदानि न्यूनानि
प्रत्येकं शब्दे तत्र धातुः भवति, प्रत्ययाः भवन्ति, तत्र उपसर्गाः भवन्ति। एतेषां गुणनेन शब्दनिर्माणं भवति इति। अहं तदा तं पृष्टवान्, शब्दः कथं भवति इति। तदा उक्तवान्, एतस्य धातुः रम् धातुः। रम्, रमन्ते यस्मिन् योगिनो सः रामः इति उक्तवान्। तद् दृष्ट्वा अरे राम, कृष्ण शब्दः इति अहं पृष्टवान्, रामेण सह कृष्णः। कर्ष धातुः इति, कर्षते इति कृष्णः। सः उक्तवान् कर्षणात् कृष्णः, रमणात् रामः इति उक्तवान्। एवम् एकैकशब्दस्य निर्माणमपि विशिष्टम् इति सः उक्तवान्। एवम् अहं पश्यन् अस्मि एतादृश अंशाः। तत्र नूतनशब्दानां सः एतदपि उक्तवान्, अत्र प्रकृतिः तथा प्रत्ययः इति द्विधा विभाजनं शक्यते इति। अहम् एतद् किं प्रकृतिः तथा प्रत्ययः, एतद् किम् इति अहं पृष्टवान्। तदा सः उक्तवान्, एषा व्यवस्था केवलं संस्कृते एव अस्ति। यथा रामः शब्दः यः अस्ति, तत्र रमु इति प्रकृतिः, रमु घै, एतद्द्वयं युक्त्वा योजयित्वा रामशब्दस्य व्युत्पत्तिः भवति इति। इत्युक्ते द्रष्टुं केवलम् अक्षरद्वयम्। इदानीम् ओबामा शब्दस्य व्युत्पत्तिः का इति पृच्छति चेत् आङ्ग्लभाषायां तस्य विवरणं किमपि नास्ति। किन्तु संस्कृतभाषायां यः कोऽपि शब्दः भवतु, अहम् अनुक्षणम् एक क्रियापदम् अहं पृष्टवान्। इदानीं पठति इति अस्ति शब्दः, तत्र किम् इति अहं पृष्टवान्। अनुक्षणं सः उक्तवान् पठ् धातुः इत्युक्ते प्रकृतिः, धातुः प्रकृतिः एतत् समानमेव। पठ् धातुः, ति इति प्रत्ययः, पठति, लिखति, लिख् धातुः, ति प्रत्ययः इति। इत्युक्ते इट्स् ए फार्मुला डिरैव्ड्, एकसूत्रं। संस्कृतस्य एतादृश एका व्यवस्था अस्ति। नूतन शब्दनिर्माणसामर्थ्यं वास्तविकम् अहं पश्यन् अस्मि। अनन्तकोटि शब्दनिर्माणसामर्थ्यं, वर्ड जनरेटिंग पवर् कीदृशम् इत्युक्ते 2000तः अपि अधिकधातवः सन्ति, 2000 प्लस्। 21 उपसर्गाः सन्ति, 200 प्रत्ययाः सन्ति। एतेषां गुणनेन इत्युक्ते मल्टिप्लिकेशन्, काम्बिनेशन् तावदेव न, एतेषां गुणनेन शब्दनिर्माणम् एकं, लक्ष कोटि शब्दानां निर्माणम्। एतेन सह समस्तपदम् इति एकमस्ति। अहं मम सम्भाषणे समस्तपदानामेव अधिक उपयोगं करोमि। किमर्थम् इत्युक्ते नो चेत् प्रत्येकं शब्दस्य विभक्तिः का इति अन्वेष्टव्या भवति। अहं समस्तपदं कृत्वा अन्तिमपदाय एव अहं विभक्तिं योजयामि। तत्तु वैज्ञानिकमेव, शास्त्रीयमेव। अहं पृष्टवान् अपि, एकवैयाकरणं पृष्टवान्, महोदय सरलतया अहम् एवं कुर्वन् अस्मि, एतत्तु किं व्याकरणबद्धं वा इति। भवतः भाषणं 100% पाणिनीयम् इति उक्तवान् सः। 100%। मम मनसि चिन्ता आसीत्, अहं सम्यक् वदन् अस्मि वा न वा इति। अहम् एकवारं IIIT, इंडियन इंस्टिट्यूट ऑफ इंफॉर्मेशन टेक्नोलॉजी इति अस्ति, हैदराबाद नगरे, भाग्यनगरे, तत्र अहं गतवान् आसम्। तत्र दृष्टवान्
संस्कृतस्य अपि तत्र मध्ये मध्ये संस्कृतस्य कक्षाः चलन्ति। तत्र अरे IT IIIT इंडियन इंस्टिट्यूट ऑफ इंफॉर्मेशन टेक्नोलॉजी कंप्यूटर शिक्षणमेव पाठयन्ति, कंप्यूटर सङ्गणक विज्ञानं पाठयन्ति। तत्र ग्रन्थालये एकं पुस्तकं दृष्टवान् अहं, सङ्गणक संस्कृत शब्दकोशः। 2000 शब्दाः सन्ति, सङ्गणक सम्बद्ध शब्दाः एव सन्ति संस्कृतेन। सर्वं शास्त्रबद्धं लिखितवान् अस्ति। धातुः, तस्य प्रत्ययः, तस्य उपसर्गः एवं लिखितवान् अस्ति। सङ्गणक संस्कृत शब्दकोशः इत्युक्ते संस्कृते नूतन शब्दनिर्माण सामर्थ्यं कीदृशम् इति अहं दृष्टवान्। संस्कृते एतदपि अहं दृष्टवान् अस्मि। इदानीम् आङ्ग्लभाषायाम् आङ्ग्लव्याकरणे एक्टिव् वाಯ್ಸ್ प्यासिव् वाಯ್ಸ್ इति भवति। संस्कृते कर्तरि कर्मणि इति सामान्यतया अहं पत्राचारद्वारा पठनसमये अहं व्याकरणम् अधिकं न जानामि, किन्तु तत्र कर्तरि प्रयोगः, कर्मणि प्रयोगः, अहं कर्तरि प्रयोगः कर्तरि प्रयोगः इति अहं चिन्तितवान् आसम्, किन्तु अत्र पश्यामि कर्तरि नास्ति, कर्तरि प्रयोगः भिन्नः एव। एवं रामः पठति इति कर्तरि प्रयोगः, रामेण पठ्यते इति कर्मणि प्रयोगः। एतत् कर्मणि प्रयोगः बहु सुन्दरः। एवं आङ्ग्लभाषायामपि अहं तु किञ्चित् तोलनमपि करोमि। रामः पठति, रामः स्टडीस् अथवा रामः रीड्स्, राम रीड्स् द बुक्, रामः पुस्तकं पठति, रामेण पुस्तकं पठ्यते, बुक् इस् रेड् बै राम इति द्वितीयं। सम्यक् एव। एक्टिव् वाಯ್ಸ್ प्यासिव् वाಯ್ಸ್। संस्कृते अहं दृष्टवान् अन्य एक वाಯ್ಸ್ अस्ति संस्कृतस्य, भावे प्रयोगः इति। पुष्पं विकसति। अहं वैयाकरणं पृष्टवान्, एतत् पुष्पं विकसति कर्तरि प्रयोगः खलु इति। सः उक्तवान्, आम् कर्तरि प्रयोगः पुष्पं विकसति, किन्तु पुष्पेण विकस्यते, एषः भावे प्रयोगः। पुष्पेण पुष्पं किं विकसति इति पृष्टवान्। पुष्पं किं विकसति तस्य विवरणं नास्ति। तदा सः उक्तवान्, भावे प्रयोगे पुष्पेण विकस्यते। आङ्ग्लभाषायाम् एतादृशप्रयोगः नास्ति। तत्र कर्तृवाच्यम् अस्ति, कर्मवाच्यम् अस्ति, किन्तु भाववाच्यं नास्ति। संस्कृतस्य एषा एका विशेषता। अहं यद्यद् मम कृते स्फुरति अहं तथा एव वदन् अस्मि, बहु क्रमबद्धरूपेण वदन् अस्मि इति न चिन्तयन्तु। संस्कृतलेखनम्, इदानीं संस्कृतलिपिः अपि नासीत्, तदा संस्कृतमासीत् इति वयं शृण्मः वेदानां विषये इत्यादि। किन्तु संस्कृतलिपिः तत्र ब्राह्मीलिपिः, शारदालिपिः, अन्यलिपिषु अपि अस्ति, किन्तु सामान्यतया तदारभ्य अद्यपर्यन्तम् इदानीमपि देवनागरी लिपिः तु अस्ति एव। संस्कृतम् इति वदति चेत् देवनागरी लिपिः। देवनागरी लिपिमपि अहं पश्यामि कथं लिखन्ति इति। तत्र रेखा अस्ति, संस्कृते रेखालेखनम् अस्ति। उपरि रेखां लिखामः, लम्बमानरेखामपि लिखामः। क तत्र रेखा अस्ति, ख पुनः रेखा अस्ति, ग तत्रापि लम्बरेखा अस्ति, घ पुनः लम्बरेखा अस्ति, अ आ ई मध्ये अपि लघु लम्बरेखा अस्ति। एवं अ आ इ ई उ एवं
देवनागरी लेखने वयं पश्यामः रेखालेखनम् अत्यन्तं सरलं। तेन सह तत्र वर्तुललेखनम् अपि अस्ति। इदानीं कन्नडभाषा अस्ति, रेखालेखनम् अतिन्यूनं, वर्तुललेखनम् एव अधिकं। तमिळ् भाषा अस्ति, तत्र रेखालेखनमेव अधिकं। किन्तु संस्कृते रेखा, लम्बरेखा अपि अस्ति, दीर्घरेखा अपि अस्ति, वर्तुलमपि अस्ति, हस्तचालनं पृष्ठे अपि करणीयं भवति, अग्रे अपि करणीयं भवति। ह इति लेखनीयम् अस्ति, हृदयम् इति लेखनीयम् अस्ति। चिन्तयन्तु कथं लेखनीयं हृदयम् इति। एवं कृत्वा उपरि अधः एवम् अग्रे पृष्ठे इत्युक्ते हस्तचालनकौशलम्, न्यूरोमस्कुलार् मूव्मेंट। संस्कृतस्य एतादृशी एका विशेषता वयं द्रष्टुं शक्नुमः। संस्कृतलेखनं यः सरलतया करोति, प्रारम्भतः अभ्यासं कृतवान्, तत्रापि संस्कृते संयुक्ताक्षराणि अधिकानि, समस्तपदानि अधिकानि। इत्युक्ते निरन्तरं लेखनीयं भवति, अनन्तरं तत्र समस्तपदानि अपि अधिकानि। इति कारणेन यः संस्कृतं लेखितुं शक्नोति सः हस्तचालनकुशलतां सम्यक् प्राप्तुं शक्नोति। एकः माम् उक्तवान्, भवान् पश्यतु, लण्डन् नगरे अथवा अमेरिका देशे मुख्यनगरेषु वैद्याः ये सन्ति, तत्र सर्जन्स्, शल्यचिकित्सकाः ये अधिकाः ये सन्ति, तेषु अत्यधिकजनाः भारतीयाः। ते देवनागरी लेखनम् अधिकं जानन्ति इति कारणेन ते उत्तमशल्यचिकित्सकाः। कियत् प्रमाणेन सत्यं न जानामि, किन्तु एतत् तु श्रुतवान् अस्मि। एकः मम कृते लण्डन् नगरस्य एक विद्यालयस्य तस्य प्रास्पेक्टस् प्रेषितवान् आसीत्। तस्य तेषां वेब्सैट् पश्यतु, sanskrit@सेंट जेम्स इति सः प्रेषितवान्। सेंट जेम्स इंडिपेंडेंट स्कूल लण्डन्, तत्र ते संस्कृतभाषां LKG तः कंपल्सरी पञ्चमकक्षापर्यन्तम् अनिवार्यं कृतवन्तः। किमर्थम् इति ते लिखितवन्तः, संस्कृत has a perfect system of sound and grammar which gives the child an excellent base for the study of all the languages. Children love the order and beauty of the sound and the letters. जनाः, सः लिखितवान्, एवं लिखितवान् अस्ति, studying Sanskrit gives children access to one of the greatest stores of literature and children love the stories. तेन सः उक्तवान् अस्ति, not just that, सः उक्तवान्, we have made Sanskrit a compulsory subject because it helps students grasp mathematics, science, as well as all the Indo-European languages better. संस्कृतं यः कोऽपि पठति सः सरलतया अन्यभाषाः अवगन्तुं शक्नोति। तावदेव न, गणितं विज्ञानम् अपि अवगन्तुं शक्नोति इति। It gives them brilliant linguistic training. Sanskrit scriptures are inspiring and full of philosophical concepts, which is why we teach Sanskritam. तत्र सेंट जेम्स विद्यालयस्य तत्र प्राध्यापकः वदति, इत्युक्ते संस्कृतम् it is full of principle, precision and flexibility. It has a rich
and uplifting effect even if you hear its sound without meaning. केवलं संस्कृत श्रवणेन अपि भवान् उत्तमं परिणामं प्राप्तुं शक्नोति. द संस्कृत इफेक्ट इति एकः उक्तवान् अस्ति. संस्कृत इफेक्ट इत्युक्ते वेदमन्त्राणां श्रवणं भवान् करोति चेत् भवतः स्मरणशक्तिः वर्धते. एक पाश्चात्य वैज्ञानिकः इत्युक्ते केवलं भवान् अर्थमपि न जानाति, भवान् उच्चारणमपि न करोति, केवलं शृणोति, भवतः मेमोरी पवर् वर्धते इति सः वदति. मेमोरी पवर् वर्धते एव न, सः वदति cognitive effect. Then what we discovered from structural MRI scanning was remarkable. Numerous regions in the brain of the Pandits were dramatically larger than those of controls, with over 10% more grey matter across both cerebral hemisphere and substantial increases in cortical thickness. इति संस्कृत इफेक्ट विषये एकः वैज्ञानिकः सः उक्तवान् अस्ति. द संस्कृत इफेक्ट इति. अहम् एकवारं ऋषिकेशे संस्कृतभारत्याः उत्तराखण्डप्रान्तस्य सम्मेलनम् आसीत्, तत्र गतवान् आसम्. तत्र भोजनसमये अहं दृष्टवान्, एकः प्रतिनिधिरूपेण एकः मम पार्श्वे उपविष्टवान् आसीत्. अहं तं पृष्टवान्, भवतः परिचयः कः, भवतः नाम किम् इति. अलभ्य सिंह, पश्यतु नाम अपि विशिष्टम्. अलभ्य सिंह, भवान् किं करोति इति अहं पृष्टवान्. सः उक्तवान्, ऐ एम् PhD फ्रम् IIT खरग्पुर्. खड्गपुरतः सः IIT मध्ये पठितवान् अस्ति. सः PhD. अहं पृष्टवान्, वाट् इस् द रिलेशन्, भवतः संस्कृतेन सह सम्बन्धः कः, भवान् कथं संस्कृतभारती सम्मेलनं प्रति आगतवान्, संस्कृतं प्रति आगतवान् इति अहं पृष्टवान्. तदा सः उक्तवान्, अहं द्वितीयवर्षस्य B.Tech कुर्वन् आसम्. अकस्मात् एकस्मिन् दिने मम सम्पूर्ण स्मरणशक्तिः गता. सम्पूर्णं 100%. मम पुरतः मम हास्टेल् रूम्मेट् अस्ति, तस्य नाम अपि अहं न स्मरामि. एतादृशी अवस्था आगता. अहं यत्किमपि पठामि तत् स्मर्तुमेव न शक्नोमि. मम धारणसामर्थ्यमेव गतं, स्मरणसामर्थ्यं गतं. किं करणीयमिति न ज्ञायते. तस्मिन् समये मम एकः प्राध्यापकः उक्तवान्, महोदय, भवान् भगवद्गीतां कण्ठस्थीकरोतु. अहम् उक्तवान्, अहम् अन्यस्य नाम अपि न स्मरामि, भगवद्गीता स्मरणं कथं कर्तुं शक्नोमि. न भवता भगवद्गीता कण्ठस्थीकरणीया, प्रतिदिनम् एकं श्लोकं कण्ठस्थीकरोतु. न महोदय, अहं कथं कर्तुं शक्नोमि, सर्वं विस्मरामि. न, भवान् 10, 20, 50 वारं भवान् अभ्यासं करोतु, अहं भगवद्गीतां ददामि इति उक्तवान्. अस्तु इति स्वीकृत्य गीता अभ्यासं, धर्मक्षेत्रे कुरुक्षेत्रे, धर्मक्षेत्रे कुरुक्षेत्रे, धर्मक्षेत्रे कुरुक्षेत्रे, समवेता युयुत्सवः, समवेता युयुत्सवः, एवं 10 वारम् उक्त्वा धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः, एवं कृत्वा प्रथमश्लोकस्य कण्ठस्थीकरणं कृतवान्. द्वितीयदिने प्रथमश्लोकम् उक्त्वा द्वितीयश्लोकस्य आरब्धवान्. एवं मम अभ्यासः आरब्धः. भवान् आश्चर्यम् अनुभवेत्. अनन्तरम् एकैकदिवसे श्लोकद्वयं, त्रयं, चतुष्टयं
अहम षण्मासाभ्यन्तरे संपूर्ण गीतां कंठस्थीकृतवान्। केवलं गीता न, मम अन्यद् यद्यद् विस्मृतवान् तत्सर्वं स्मरणीकृतवान् अहं। ततः मम मुखे भाषा आगता। केवलं भाषा एव न, अहं यद्यद् पश्यामि तस्य सर्वस्य स्मरणं, यद् शृणोमि तस्यापि स्मरणं, यद् पठामि तस्यापि स्मरणम्। अनन्तरं मम बीटेक् अभवत्, एम्टेक् अभवत्, तत्तेव PhD मपि कृतवान् अस्मि। अद्य अहं कियत् किमपि अस्मि तद् भगवद्गीता कंठस्थीकरणेन अस्ति, संस्कृतकारणेन अस्ति इति उक्तवान् अलभ्यसिंहः। संस्कृतम् एतादृशम्। एकः वैद्यः, मुम्बै महानगरस्य वैद्यः, तस्य नाम अहं विस्मृतवान् अस्मि। एकवारम् एक पेशेंट, सः स्पीच थेरपिस्ट, तत्र एकः रोगी रुग्णः आगतवान् आसीत्। रुग्णः कः इत्युक्ते एकवारं कुत्रचित् अपघातः जातः। अपघाते तस्य मुखात् शब्दः न आगच्छति, केवलं संकेतं करोति, आ आ आ आ आ इति वदति, भाषा एव न आगच्छति। तं स्वीकृत्य मुम्बै नगरम् आनीतवन्तः, एतस्य समीपे आनीतवन्तः। ये सः तत्र ओङ्कारस्य उच्चारणं कारितवान्। प्रारम्भे ओङ्कारस्य ओम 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 वदतु, न गज आ इति आ आ आ आ उ ओम इति आरब्धवान् कष्टेन, किन्तु प्रतिदिनं तदेव अभ्यासं कारयित्वा अनन्तरं संस्कृतवर्णमाला अभ्यासं कारितवान्, अनन्तरं श्लोकानाम् अभ्यासं कारितवान्। तस्य भाषा एवं जाता। अहं कुत्रचित् एक कार्यक्रमे सः आगतवान् आसीत्। सः उक्तवान्, स्व अनुभवम् उक्तवान्। चेन्नै नगरे तत्र सम्मेलने आगतवान् आसीत्। अहं मुम्बै गतवान् आसम्। तत्र एतद् एवम् एषः चिकित्सकः आसीत्। सः चिकित्सकः संस्कृतभारती सम्मेलने तस्य भाषणार्थं वयम् आहूतवन्तः। सः आगच्छति इति कुत्रापि पत्रिकायां दृष्ट्वा एषः तं वैद्यं मेलितुम् आगतवान् आसीत् चेन्नै महानगरे। इत्युक्ते एतादृश उच्चारणम् इत्युक्ते कल्पेश गाजीवाला इति सः वदति। होली फैमिली हॉस्पिटल एंड रिसर्च सेंटर बांद्रा, रामकृष्ण मिशन हॉस्पिटल खार, सैफी हॉस्पिटल चर्नी रोड, ऑली एवर जंग नेशनल इंस्टीट्यूट ऑफ हियरिंग हैंडीकैप्ड मुंबई। अत्र सर्वत्र स्पीच, the evaluation of speech in an individual with cleft palate is difficult and existing classification of phonemes is complicated. Sanskrit, an ancient language, has an arrangement of alphabets that is orderly and scientific and therefore provides a simple means to understand the production of phonemes and memorize them. Sanskrit is a valuable tool for evaluating cleft palate speech. इति सः उक्तवान् अस्ति। इत्युक्ते संस्कृतस्य एतादृश अंशाः अहम् एतदपि पश्यामि। इदानीम् अन्यभाषासु कन्नडभाषायां नमस्कार इति वदन्ति। तत्र विसर्गस्य प्रयोगः न्यूनः। नमस्कार, निन्न ಹೆಸರೇನು ದಿನೇಶ इति वदन्ति। कन्नड कोंकणी भाषा मम मातृभाषा, तुगल नाम कसने मेगल नाव दिनेशु इति वदन्ति। बंगाले दिनेशो इति वदन्ति। एवं हिन्द्यां दिनेश इति वदन्ति, हलन्तं कुर्वन्ति। एकैकभाषायां
इदानीम् एतेभ्यः शब्देभ्यः संस्कृते वक्तव्यं चेत् तत्र अनुस्वारस्य अथवा विसर्गस्य योजनं वयं कुर्मः। विभिन्नपदेभ्यः तत्र विसर्गस्य, विशेषतया पुल्लिङ्गे विसर्गस्य प्रयोगः भवति। दिनेशः, केशवः, माधवः, प्रशान्तः, गोविन्दः, प्राणायामस्य प्रभावः भवति। तत् कोऽपि उक्तवान् बाह्यकुम्भकं भवति इति। एतद् बाह्यकुम्भकम् अपि स्यात्। दिनेशः इति बाह्यकुम्भकं स्यात्। एवं संस्कृते प्रतिशब्दे एतदस्ति। केशवः, नारायणः, गोविन्दः, माधवः, एवं ऋषिकेशः, पद्मनाभः। अन्यः एकः उक्तवान् संस्कृते अनुस्वारस्य अपि प्रयोगः। तदपि सत्यं। सर्वत्र इदानीम् अहं पश्यामि पुष्पं, फलं, तोयं, भवनं, विमानं, नगरं, अं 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 भ्रामरी प्राणायामस्य एते एव शब्दाः। अन्य भाषासु, हिंदी में क्या होगा? भवनम नास्ति, भवन, विमान, नगर, भवना, नगरा, विमाना कन्नड भाषायां भवति। भवनमु, नगरमु, विमानमु, मु इति मु इति पूर्णाक्षरं भिन्नं, किन्तु भवनम अं इति अनुस्वारस्य एव प्रयोगः संस्कृते अत्यधिकः इति कारणेन तत्र भ्रामरी प्राणायामस्य परिणामः लभ्यते इति एकः। अन्यदपि एकः उक्तवान्, पश्यतु तत्र कपालभाति, बाबा रामदेवः अत्यधिकं कपालभातिं कारयति। कपालभाति अपि संस्कृते अस्ति। यथा प्रह्लाद, ब्रह्म, ब्राह्मणः, ब्रह्मवस्तु, एवं अहम इति, अहम ब्राह्म, प्रह्लाद इत्युक्ते संस्कृतस्य उच्चारणं वैज्ञानिकं, तस्य स्वास्थ्यवर्धकं, तस्य परिणामः तादृशः इति। अन्यदपि अहं पश्यन् अस्मि। इदानीं संस्कृते अनुस्वारस्य पुरतः वर्गीयव्यञ्जनम् आगच्छति इति चिन्तयतु। इदानीम् अनुस्वारस्य पुरतः वर्गीयव्यञ्जनम् आगच्छति चेत् तस्य पञ्चमवर्णस्य एव उच्चारणं करणीयम् इति अस्ति। यथा अङ्कः इति अस्ति, तत्रापि अनुस्वारः आगच्छति कस्य पुरतः। तदा तस्मिन् पदे अङ्कः क ख ग घ ङ इति उच्चारणं भवति। अण्डः, तत्र ट ठ ड ढ ण नकारः आगच्छति, अण्डः इति आगच्छति। इदानीं पंपा इति अस्ति, तत्र पकारस्य पूर्वं तु प फ ब भ म आगच्छति, मकारः आगच्छति। चकारस्य पूर्वं काञ्ची इति वक्तव्यं, तत्र च छ ज झ ञकारः आगच्छति। इदानीम् अन्त्यम् इति वक्तव्यं, त थ द ध नकारः आगच्छति। संस्कृते तथा एव लिखामः, किन्तु अहम् आङ्ग्लभाषां पश्यामि। आङ्ग्लभाषायां डिफरेण्ट् टकारः आगच्छति। डिफरेण्ट् इति यदस्ति तत्र DIFFERENT अस्ति। MT किमर्थं नास्ति?
डिफरेंट इति उच्चारणं कर्तुं न शक्यते। संस्कृतस्य सूत्रम् आङ्ग्लभाषायाम् अपि अस्ति। डिफरेंट एन्टि इन्डिफरेंट तत्र डकारः डि तस्य पूर्वम् इन्डिफरेंट IN एव आगच्छति। नकाराय तेषाम् अस्ति अक्षरं नास्ति, समीपस्थ अक्षरम् इति N स्थापयन्ति। इन्डिफरेंट प्रॉपर ततः पूर्वम् इम्प्रॉपर इम् तत्र किमर्थम् एम् आगतम् N भवेत्। डिफरेंट इन्डिफरेंट प्रॉपर इन्प्रॉपर न भवति इम्प्रॉपर। किमर्थम् इत्युक्ते प फ ब भ म करेक्ट इनकरेक्ट क ख ग घ ङ कृते शब्द तत्र अक्षरं नास्ति, वर्णः नास्ति, तदर्थम् n इनकरेक्ट। एवं त थ द द न इदानीम् इन्डिफरेंट अहम् उक्तवान्। अहं पश्यन् अस्मि क च चकारे अपि तथा एव तेषां च छ ज झ ञ। एवं जस्ट इति अस्ति, अनजस्ट, जस्टिस, इनजस्टिस IN इति एव स्थापयन्ति। इत्युक्ते संस्कृतस्य सूत्रं वैज्ञानिकम् अस्ति इति कारणेन विश्वस्य सर्वभाषासु अपि समानं वयं द्रष्टुं शक्नुमः। अनन्तरं समयः जातः, इतोपि निमेषत्रयम् अहं स्वीकरोमि। ओंकारस्य उच्चारणं ध्यानार्थं विश्वे सर्वत्र कुर्वन्ति। किमर्थं कुर्वन्ति? ओंकारः इत्युक्ते संस्कृतस्य वर्णत्रय तत्र अ उ तथा म अक्षरत्रयं युक्तम् अस्ति। तेन संपूर्ण शरीरस्य उपरि, संपूर्ण मनसः उपरि तत्र एकाग्रता आगच्छति। तस्य मस्तिष्कस्य तरंगाः, मस्तिष्के तादृश तरंगाः आगच्छन्ति इति ते वदन्ति। संस्कृतस्य वैज्ञानिकतायै इतोपि एक कारणम् अपि वयं द्रष्टुं शक्नुमः। यथा आवश्यकतायां सत्यां तत्र अन्यभाषातः अपि शास्त्रोक्तरीत्या शब्दस्वीकरणव्यवस्था अस्ति। यथा रेल, ट्रेन, रेल यानं, बस यानं, कार यानं संस्कृते स्वीकर्तुम् अन्यभाषासु अत्र संस्कृते नूतन शब्दनिर्माण सामर्थ्यमपि अस्ति, स्वीकरण सामर्थ्यमपि अस्ति। न्यून शब्देषु अधिक विचाराणाम् अभिव्यक्तिः तदपि संस्कृते अस्ति। संस्कृतम् अनएम्बिग्युअस, निस्सन्दिग्धम् इति कारणेन संस्कृत विषये एतदपि वदन्ति। इदानीं कंप्यूटर संगणकाय अति उत्कृष्टा भाषा संस्कृतम् इति वदन्ति। किमर्थम् इत्युक्ते संगणकस्य शब्दाः एवं भवन्ति। तत्र फीडिंग कृते बैनरी सिस्टम अस्ति, कंप्यूटिंग कृते डेसिमल सिस्टम अस्ति। संस्कृते दशमान पद्धतिः अपि अस्ति। पिङ्गलस्य छन्दश्शास्त्रे सः वैज्ञानिकः उक्तवान्, पिङ्गलस्य छन्दश्शास्त्रे बैनरी सिस्टम अपि अस्ति। वर्णः यः कोऽपि वा भवतु, लघु अथवा गुरुः इति भवान् स्पष्टं विभाजयितुं शक्नोति। संस्कृते एषा पद्धतिः अस्ति इति कारणेन भवान् बैनरी सिस्टम आनेतुं शक्नोति। एतस्मिन् विषये इदानीम् अनुसन्धानं चलति।
ते वदन्तः सन्ति आर्टिफिशियल् इंटेलिजेंस कृते संस्कृतम् अत्यन्तं सूक्तभाषा भविष्यति इति रिक् ब्रिग्स् उक्तवान् अस्ति। नासा वैज्ञानिकः इदानीं प्रायः 40 वर्षपूर्वं 35 वर्षपूर्वं नासा जर्नल् मध्ये एव सः लिखितवान् अस्ति कंप्यूटर् कृते एतदेव एषा एव भाषा भवितुम् अर्हति। किमर्थम् इत्युक्ते अनएम्बिग्युअस् शब्दरचना एवमस्ति, वाक्यरचना कारकाधारित वाक्यरचना अस्ति, कारकव्यवस्था कर्तृ कर्म करण संप्रदान अपादान अधिकरण एवं षड् कारकाः तथा सप्त इति कारणेन विदौट् एनी एम्बिग्युइटी अभिव्यक्तिः भवति निस्सन्दिग्धरीत्या। एषा व्यवस्था अस्ति इति कारणेन एव खलु ख्यातवाक्यं सर्वे वदन्ति अहं विद्यालयं गच्छामि, विद्यालयम् अहं गच्छामि, गच्छामि अहं विद्यालयं, गच्छामि विद्यालयम् अहम्। एवं सामान्यवाक्यानां पदविन्यासः एवं शक्यते इति वैज्ञानिकतायाः एतदेकम्। अनन्तरं पाणिनिव्याकरणस्य वयं पश्यामः, वयं सर्वे अपि जानीमः। एवं भाषा अद्य भाषाः याः सन्ति तत्र सर्वत्र अपि संस्कृतस्य गुणाः एतादृशाः सन्ति इति कारणेन संस्कृतं वैज्ञानिकम् इति कारणेन विश्वे सर्वत्र संस्कृतस्य अध्ययनं चलति। एकेपि तद् विश्वस्य G20 कंट्रीस् इति वदामः, तत्र अमेरिका अस्ति, केनडा अस्ति, जर्मनी अस्ति, UK अस्ति, फ्रांस अस्ति, चैना अस्ति, जपान् अस्ति। एतेषु सर्वेषु देशेषु विश्वविद्यालयेषु संस्कृताध्ययनं चलति। इदानीं तु विद्यालयस्तरे अपि संस्कृतम् आरभ्यमानम् अस्ति। अमेरिका देशे वयमेव आरब्धवन्तः संस्कृत एस् फॉरेन लैंग्वेज SAFL इति। इदानीम् एवं तस्य डिमाण्ड् अस्ति। सहस्राधिकजनाः पठितवन्तः। इदानीं पाठयितुं पूर्णकालिकशिक्षकाः न सन्ति अस्माकं हस्ते तत्र, किन्तु डिमाण्ड् अस्ति, संस्कृतं पठितुम् इच्छन्ति। विश्वस्य 40 देशेषु 54,200 विश्वविद्यालयेषु in 254 यूनिवर्सिटीस् संस्कृतं पाठ्यते। भारते 45 लक्ष पाण्डुलिपिग्रन्थाः सन्ति, संस्कृतग्रन्थाः। Out of which only around 25 to 30,000 have been published. 25तः 30 सहस्रमेव तत्र प्रकाशितम्। इत्युक्ते संस्कृते एतादृश ज्ञानभण्डारः अस्ति। तत्रापि संस्कृतभाषायां तादृशज्ञान वैज्ञानिकी भाषा इति कारणेन विज्ञानसम्बद्धग्रन्थाः अधिकाः। जनाः वदन्ति केवलं वेदाः सन्ति। निश्चयेन वेदाः तु सन्ति एव। वेदानां 1134 शाखा। इत्युक्ते संस्कृतं कीदृशं वैज्ञानिकम् इति वक्तुं वेदाः एव आधारः। यदा लिपिः अपि नासीत् तस्मिन् समये अत्यन्त परिपूर्ण स्वरमाला, व्यञ्जनमाला, अक्षरमाला, यत्र भाषा एव नास्ति तस्मिन् समये भाषा इत्युक्ते संस्कृतमेव, वाक् इत्युक्ते संस्कृतमेव, सम्यक् कृतम् इति संस्कृतमेव। वेदेषु तादृशः ज्ञानभण्डारः, अपौरुषेयाः वेदाः। संस्कृतभाषा अपि वेदाः अपौरुषेयाः, वेदाः संस्कृते एव सन्ति इति कारणेन संस्कृतभाषा अपि अपौरुषेया।
and in its purest form, अत्यंतं शुद्ध भाषा रूपेण तदारभ्य सहस्र वर्षेभ्यः इदानीम् अपि अस्ति इति कारणेन the oldest language in the planet. अनन्तरं लिपिः अपि जाता. लिपि निर्माणं यदा जातं तदनन्तरमपि the oldest written language इति ओल्डेस्ट मैन्युस्क्रिप्ट इति ऋग्वेदं विश्वपरंपरा सूच्यां तदपि लिखितवन्तः. इत्युक्ते संस्कृतं तादृशम्. एवं संस्कृत it has an edge over many other languages in its scripts इति अपि इत्युक्ते तस्य लिपि अपि तस्य उच्चारणमपि. तदर्थमेव देवभाषा इति उक्तवन्तः. अस्मिन् विषये अध्ययनम् आवश्यकम्, अनुसन्धानम् आवश्यकम्, अभिव्यक्तिः अपि आवश्यकी. तदर्थम् एतादृशाः वैज्ञानिकभाषायाः अध्ययनं वयं कुर्मः. एतादृशभाषा अस्माकम् अस्ति, भारतीयभाषा अस्ति. भायाम रतम इति एक अत्यंतं वैज्ञानिकः शब्दः. भायाम रतम इति भारतं संस्कृत शब्दः. वयम् एतादृश ज्ञानस्य किमस्ति परंपरा अस्माकम् अस्ति. परंपरां रक्षयामः, वर्धयामः. वैज्ञानिकीं परंपरां, वैज्ञानिकभाषायाः, संस्कृतभाषायाः ज्ञानपरंपरां, विज्ञानपरंपरां वयं वर्धयामः, रक्षयामः, वर्धयामः इत्युक्त्वा विरमामि. वदतु संस्कृतं, जयतु भारतम्. सर्वेभ्यः मम नमस्काराः.